त्रयोदश सर्गः महापार्श्व वचोभिनन्दनम् रावणं क्रुद्धमाज्ञाय महापार्श्वो महाबलः मुहूर्तमनुसञ्चिन्त्य प्राञ्जलिर्वाक्यमब्रवीत् यः खल्वपि वनं प्राप्य मृगव्याळसमाकुलं न पिबेन्मधुसम्प्राप्तं स नरो बालिशो भवेत् ईश्वरस्येश्वरः कोऽस्ति तव शत्रुनिबर्हण रमस्व सह वै देह्या शत्रूनाक्रम्य मूर्धसु बलात् कुक्कुटवृत्तेन वर्तस्व सुमहाबल आक्रम्य सीतां वै देहीं तथा भुङ्क्ष्व रमस्व च लब्धकामस्य ते पश्चात् आगमिष्यति यद्भयम् प्राप्तमप्राप्तकालं वा सर्वं प्रति सहिष्यसि कुम्भकर्णसहास्माभिः इन्द्रजिच्च महाबलः प्रतिषेधयितुं शक्तौ सवज्रमपि वज्रिणम् उपप्रदानं सान्त्वं वा भेदं वा कुशलैकृतं समतिक्रम्य दण्डेन सिद्धिमर्थेषु रोचय इह प्राप्तान् वयं सर्वान् शत्रूंस्तव महाबल वशे शस्त्रप्रतापेन करिष्यामो न संशयः एवमुक्तस्तदा राजा महापार्श्वेन रावणः तस्य सम्पूजयन् वाक्यम् इदं वचनमब्रवीत् महापार्श्वनिबोधत्वं रहस्यं किञ्चिदात्मनः चिरवृत्तं तदाख्यास्ये यदवाप्तं मया पुरा पितामहस्य भवनं गच्छन्तीं पुञ्जिकस्थलां चञ्चूर्यमाणामद्राक्षम् आकाशेऽग्निशिखामिव सा प्रसह्य मया भुक्ता कृता विवसना ततः स्वयं भूभवनं प्राप्ता लोलिता नलिनी यथा तस्य तच्च तदा मन्ये ज्ञातमासीन्महात्मनः अथ सङ्कुपितो वेधा मामिदं वाक्यमब्रवीत् अद्य प्रभृति या मन्यां बलान्नारीं गमिष्यसि तदा ते शतधा मूर्धा फलिष्यति न संशयः इत्यहं तस्य शापस्य भीतप्रसभमेव ताम् नारोपये बलात् सीतां वैदेहीं शयने स्वके सागरस्येव मे वेगः मारुतस्येव मे गतिः नैतद्दाशरथिर्वेद ह्यासादयति तेन मां यस्तु सिंहमिवासीनं सुप्तं गिरिगुहाशये क्रुद्धं मृत्युमिवासीनं प्रबोधयितुमिच्छति नमत्तो निर्गतान् बाणान् द्विजिह्वानिव पन्नगान् राम पश्यति सङ्ग्रामे तेन मामभिगच्छति क्षिप्रं वज्रोपमैर्बाणैः शतधा कार्मुकच्युतैः राममादीपयिष्यामि उल्काभिरिव कुञ्जरं तच्छास्य बलमादास्ये बलेन महतावृतः उदयन् सविता काले नक्षत्राणामिव प्रभां न वासवेनापि सहस्रचक्षुषा युधास्मि शक्यो वरुणेन वा पुनः मया त्वयं बाहुबलेन निर्जिता पुरी पुरा वैश्रवणेन पालिता इत्याशी श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां युद्धकाण्डे महापार्श्ववचोभिनन्दनं नाम त्रयोदशः सर्गः।